दशकं 11। क्रमेण सर्गे परिवर्धमाने कदापि दिव्याः सनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैः श्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनं विविक्षून् त्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकान् उचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्षः खगेश्वरां सार्पितचारुबाहुः आनन्दयन्स्तान् अभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात्तकृपं न्यगादीः त्वदीयभृत्यावथ काश्यपात्तौ सुरारिवीरावुदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषान्यरुन्धां निजवासनान्धौ तयोर्हिरण्याक्षमहासुरेन्द्रो रणाय धावन्ननवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वाद्विनदन् गदावान् ततो जलेशात् सदृशं भवन्तम् निशम्य बभ्राम गवेषयंस्त्वाम् भक्तैकदृश्यः सकृपानिधे त्वम् निरुन्धिरोगान् मरुदालयेश। दशकं 12। स्वायम्भुवो मनुरथो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मुनिना स्वयंभूः अम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत् हा हा विभो जलमहं न्यपिबं पुरस्ताद् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्ताद् भूयोऽथ कुम्भिसदृशः समजृम्भतास्त्वम्
अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरताम् विधिरगात् सह सूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थम् विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम् तम् ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयम् विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्त बालधिरवाङ्मुखघोरघोणः तूर्णप्रदीर्णजलदः परिघूर्ण दक्ष्णा स्तोतॄन्मुनीन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलम् तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलम् कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीम् अगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशिताम् झटिति कूटकिटिर्विभो त्वम् आपातुकानविगणय्य दंष्ट्राङ्कुरेण वसुधामदधासलीलम् अभ्युद्धरन्नथ धराम् दशनाग्रलग्नम् उस्ताङ्गुराङ्गित इवाधिकपीवरात्मा उद्धूत घोरसलिला जलधेरुदञ्जन् क्रीडावराहवपुरीश्वर पाहि रोगात्। दशकम् 13। हिरण्याक्षम् तावद् वरद भवदन्वेषणपरम् चरन्तम् सांवर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरूचे नन्दन् दनुजमपि निन्दंस्तव बलम् समायावी विष्णुर्हरति भवदीयाम् वसुमतीम् प्रभो कष्टम् कष्टम् किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपथः भवन्तम् सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयम् मृग इति हसन्तम् बहुतरैः दुरुक्तैर्विध्यन्तम् दितिसुतमवज्ञाय भगवन् महीम् दृष्ट्वा दंष्ट्रा शिरसि चकिता स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्था मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदो नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे धृतममुम् निरुन्ध्यासन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिन् तव खलु गदायाम् दितिभुवो गदाघाताद्भूमौ झटिति पतितायाम् अहः भोः
मृदुस्मेरास्यस्त्वम् दनुजकुलनिर्मूलनचणम् महाचक्रम् स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलम् कालप्रतिमऋषि दैत्ये विसृजति त्वयिच्छिन्दत्येतत् करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदंस्त्वाम् समतनोत् गलन्माये मायाः त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् कराग्रेण स्वेन श्रवणपदमूले निरवधिः महाकायः सोऽयम् तव करसरोजप्रमथितो गलद्रक्तो वक्त्राद् अपतदृशेभिः श्लाघितहतिः तदा त्वाम् उद्दाम प्रमदभरविद्योतिहृदयाः मुनीन्द्राः सान्द्राभिः स्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोऽङ्घ्रौ सृगपि वदने चोदर इडा ग्रहाजिह्वायाम् ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यम् वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यम् सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगम् मे सकलमपि वातालयपते। दशकम् 14 समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनम् चरितम् ते कथयन् सुखम् निनाय समये खलु तत्र कर्दमाख्यो द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यम् भगवन्स्त्वामयुतम् समानिषेवे गरुडोपरि कालमेघकम्रम् विलसत्केलिसरोजपाणिपद्मम् हसितोल्लसिताननम् विभो त्वम् वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीम् दयिताम् न वापि पुत्रीः कपिलम् च सुतम् स्वमेव पश्चात् स्वगतिम् चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरिति नारदोपदिष्टः समगात्कर्दममागतिप्रतीक्षम् मनुनोपहृताम् च देवहूतिम् तरुणीरत्नमवाप्य कर्दमोऽसौ
भवदर्चन निर्वृतोऽपि तस्याम् दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावाद् दयिता कामकृते कृते विमानी वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयम् नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुको न्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम् कपिलस्त्वमजायथा जनानाम् प्रथयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितम् त्वम् परिपाहि माम् गदौघात्। दशकम् 15। मतिरिह गुणसक्ता बन्धकृतेष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु सक्तिम् महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैः नाज्यते पूरुषोऽयम् यदि तु सजति तस्याम् तद्गुणांस्तम् भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः विमलमतिरुपात्तैः आसनाद्यैर्मदङ्गम् गरुडसमधिरूढम् दिव्यभूषायुधाङ्गम् रुचितुलिततमालम् शीलयेतानुवेलम् कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिधोघ प्रख्यचिन्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः अहः बहुलहिंसा सञ्चितार्थैः कुटुम्बम् प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनाम् मय्यभक्तः कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपिबत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाधोपगामी मयि निहितमकामम् कर्म तूदक्पथार्थम् कपिलतनुरिति त्वम् देवहूत्यै न्यगादीः इति सुविदितवेद्याम् देवहे देवहूतिम् कृतनुतिमनुगृह्य त्वम् गतो योगसङ्घैः
विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्याम् परमकिमु बहुक्त्या त्वत्पदाम्भोजभक्तिम् सकलभयविनेत्रीम् सर्वकामोपनेत्रीम् वदसि खलु दृढम् त्वम् तद्विधूयान्मयान्मे गुरुपवनपुरेश त्वय्युपाधत्स्व भक्तिम्। दशकम् 16। दक्षो विरिञ्जतनयोत्थमनोस्तनूजाम् लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधाम् च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् नारायणं नरसखं महितानुभावम् यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः दैत्यं सहस्रकवचं कवचैः परीतम् साहस्रवत्सरतपः समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मम् त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रचिघायमारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वाम् भीतस्वयाथ जगदे मृदुहासभाजा भीत्यालमङ्गजवसन्तसुराङ्गनावो मन्मानसं त्विहजुषध्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामथैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तां त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरूर्वशीं ताम् दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन्महिमामवर्षात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोन्धो नात्यादृतस्त्वमयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वम् यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् क्रुद्धे शमर्दितमखः स तु कृत्तशीर्षो देवप्रसादितहरादथ लब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिम् सत्वं प्रशान्तिकर पाहि मरुत्पुरेश। दशकं 17। उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगतिः शरणं गताभूत् अङ्गे पितुः सुरुचिपुत्रकमुत्तमं तम् दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन्
आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् सापि स्वकर्मगतिसन्तरणाय पुंसाम् त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्णहृदये नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनाः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवार्थितस्त्वमुदयत्करुणार्द्रचेताः त्वद्रूपचिद्रसनिलीनमतेः पुरस्ताद् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितं तम् दृग्भ्यां निमग्नमिव रूपरसायनेते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसि दरेण तथादरेण तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्यूचुषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनोक्त्या शान्त्या प्रसन्नहृदयाद्धनदादुपेताद् त्वद्भक्तिमेव सुदृढाम् अवृणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयाताः मात्रा समं ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वम् वातालयाधिपनिरुन्धि ममामयौघान् दशकम् 18 जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमना वनं गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात्
खलजनभीरुकैर्मुनीन्द्रैः तन्मात्राचिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथितादथोरुदण्डाद् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुतभाविभूरिवीर्यः वेनार्त्या कबलितसम्पदम् धरित्रीम् आक्रान्ताम् निजधनुषा समामकार्षीः भूयस्ताम् निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दम् सुरभितनो मदूदुहस्त्वम् आत्मानं यजति मखैस्त्वयित्रधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमख एत्यनीचवेषः हृत्वाश्वं तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तम् वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथा स्वयं स्वम् तद्दत्तं वरमुपलभ्य भक्तिमेकाम् गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठाः सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् दशकं 19 पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसः सुरान् अजीजनत्वत्करुणाङ्गुरानिव पितुः सिसृक्षोन्निरतस्य शासनाद् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवत्तीर्थमिदं समागतो भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवं जपन्तस्तममीजलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीष्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषाम् अतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषाम् गृहयातनारदप्रदर्शितात्मा भवदात्मतां ययौ कृपाबलेनैव पुरः प्रचेतसाम् प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसां तावदयाचतामपि
त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनाम् भवद्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधादहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयामवाप्यता त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीश वातालयनाथ पाहि माम्। दशकं 20। प्रियव्रतस्य प्रियपुत्रभूताद् आग्नीद्रराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधाबर्हिषि विश्वमूर्ते नाभिप्रियायाम् अथ मेरुदेव्याम् त्वमंशतो भूर्षभाभिधानः अलोकसामान्यगुणप्रभावप्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्षकृतादमर्षाद् ववर्षनास्मिन्न जनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेनद्व्यदधासु वर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तव शेषपुत्राः तपोबलाद्भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचारकृत्स्नाम् महीमहीनात्मरसाभिलीनः शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपम् दवाहृताङ्गः कुटकाचले त्वं
तापान्ममापाकुरुवातनाथ